कावेरी लहरी महीभृत्तुङ्गस्ते जगति विदितो भाति जनको महीयान् हि प्रेयान् भवति भुवि रत्नाकर इति अपि स्वर्णस्थानान्यतिशतमुदच्छन्ति तटयोः श्रियन्ते कावेरी प्रतयितुमलं कः कविरपि अयि त्वां तुष्टुषोर्जितसुरसरित्पूरविभवे तनूजे सह्याद्रेः सततमपि गीतां बुधवरैः सुदाह्यां भूभूत्कुलवरशिरोललितरसां विदेहि त्वत्तुल्यां जननि मम वाचं कविनुतां त्वमङ्के सह्याद्रेर्भवसि ननु बालेव विमले क्रमाद् वृद्धिं भूयो भजसि भुवनस्यास्य भृतये परं चोलान् बालानिव जननि सम्वर्ध्य पयसा तनुभूता वार्धिं प्रविशसि विनीतेव वनिता भवानी संसक्ता विलसति भक्त्या गिरिसुता तव श्रीरङ्गेऽसौ वसति विमले श्रीपतिरपि भजन्ते वेणीं ते स्फुटतरमशेषाः सुमनसो विशुद्धिस्ते वाचामपि सरणिमाचा मतितरां पतिं पारावारं परमभिसरण्यां गिरिवरात् सुमस्वायादेन्याः स्फुटकमलमुख्या मृदुगतेः वहन् गङ्गां तुङ्गमपि हि सुषमां दुष्टुमसमां गिरिनुच्चैरेष श्रयति गिरिशस्ते तटगतान् सुताशैलस्य त्वं भजसि भुवि सारस्यमसं प्रपन्ना देवी त्वं लवणजलधिं चासि मधुरा वहन्ति निम्ने स्वान्नमयसि च लोकानुपरिगान् महीयान् मातस्ते मनसि नहि मे माति महिमा महत्तन्मायूरं महितमपि मध्यार्जुनपुरं महीशूरं मातर्मिलितघनसारं भुवि परं तटं ते सम्प्राप्तं वरमपि परं तन्त्रिशिरसः सुतङ्गं श्रीरङ्गं गजवनमभूत् पावनमपि श्रुतिः सा वक्ति त्वां सह जननि गङ्गादिभिरपि प्रशंसन्ति त्वां च प्रतनवचनान्येव बहुधा भवत्वेतन्नूनं कचिदपि लीनीनं सुविदिता न तेकं नृत्यर्हा भुजजनपदा नामुपकृतिः कनन् कश्चित् कूपं कटुसलिलमल्पं यदि मरौ कियत्तं श्लाघन्ते भुवि स च कियन्माद्यदि हृदि विशालान् यद्येषानमृततुलितैरम्बसलिलेः चिरात् पुष्णासि त्वं कथयितुमिदं कः कमलजः कियन्तः प्रसादा जलधर प्रतश्रान्तशिरका विचित्रास्ते कूले विदधति नरान् विस्मिततरान् कियत्यो देवार्चास्तव सलिलसङ्गातिशुचयो न भूमा ते सीमां भजति मनसो मेन च गिरां स्वतः स्वच्छच्छायातटतरु सुमस्तोम सुभगा कचिन्नीलाम्बोजयतु समाश्लिष्टसलिला काचिद्दिव्यस्रवणातुलगुसृण पङ्कारुणजला नदीनां तासां त्वं भजसि तिसृणामम्ब सुषमां प्रहस्यत्पातोजं मधुरतरगुणन् मधुकरं परम्पूतं शीतं जननि तव पीयूषतुलितम् अपामेतं पूरं कलिमलहरं ते कलयतः प्रह्यस्यन्त्यक्षाणि प्रसभमपि तप्तस्य सपदि तरङ्गाश्लेषादस्तटतरुसुमामोदसुभगो मरुत्पोतः पूतस्तव पथिकलोकस्य तटयोः पुरस्वेदं स्वेदं ह्यदि जननि सादं च वपुषः समग्रं सन्तापं प्रतनमप पापं च हरति स्ववन् तीरत्यल्पा अनतिविदिता यः कलुषिताः अशक्ता गन्तुं तान् निजपदमिताः काननभवाः समुद्रस्वर्ण श्रीकलितनिज साम्या विमलिताः विदाया दाययिता गमयसि च रत्नाकरमहो अमीचूताः पूता मृदुपवनदूतास्तव तटे विराजन्ते शाखा विधृतफलभारा नततराः श्रिताग्राकञ्चालैः पिककुलवरैर्ये कलरवैः समर्चन्तो भक्त्या शरणगमे वाद्वगकुलं
चिरागन्येरन् वा कुशलमतिना तेऽम्बसिकताः परं नैताः कूले तव सुकृतशालाः सुविपुलाः वसन्तो यत्रैते पथिकयति वर्णिप्रभृतयो भजन्तीष्टानर्थान् विदित बुभुक्षा परिभवाः शतं नद्यः सन्ति स्त्रीचतुरदिनोद्वेलसलिलाः विशुष्यन्त्यो नीशाः सपदि चटकस्यापि हि मृदे नताः स्वादुस्फीतस्वसलिलभरप्रीतभुवनाः सदा नाव्या भाव्या सकलविबुधैः सम्यगिरिजा परं यन्माधुर्यं जगति पयसस्तेति विदितं फलानां भूयस्त्वलसति तरूणां तटभुवाम् अनेदृग्वाचां तद्भवति च कवीनां मधुमुचां महन्मन्ये मौग्धं जननि महिलानां च सुदृशां सुदूरादायातं सपदि मनुजं प्रागविदितं विनिश्चिन्वन् कान्त्या वदनगतया ते तटमुवं वसन्देशेऽन्यस्मिन्नपि मितमतीनामचरमो जनस्तौति क्षिप्रं यदिदमपि ते किं न महिमा श्रुतं मा भूत्थेन श्रुतमपि न वेदेऽपि विदितो न चानीचा वाचा विलसतु न चाचारसरणिः विदेशे विद्वद्भिर्विहित विनयैर्वल्गुवचनैः परं विप्रः पूज्यो भवति तव तीरः गत इति शरत्ताराकारस्फुटमणिमहाहाररुचिराः प्रतीरे ते बालाः कनकमय चेलायदमलाः चलन्ते बाष्पानः प्रवरमधिरूढा मदकला स्ततम्ब स्वद्वारि प्रसृतिभवभाग्यैककनिका पितुः प्राप्तैरर्थैः पतिपति सखीभ्योऽप्यधिगतैर्रशेषैः पुष्यन्ति भुवनमविशेषेण जननी प्रसन्ने वाजस्रं यदि कमितुरग्रेप्यमुखरा न वैरस्यं यासिक्ख भवति सुदृक्ते ननु समा अभूदेवग्रामं भवति न हि तीरं क्वचन ते न च ग्रामो विद्वद्वर विरहितो देव विकलः न दीना विद्वांसो जननी विबुधा नाल्पशरणा नदीनामन्यासां भवति किमु भाग्यं तव समां पतन्तः सह्याग्रात् पटुतरशिलदातमकुराः शरज्योत्स्रा शुभ्रास्तुलित पृथुमुक्ता मणिसराः रयानीतस्वीतातुलरुचिरमिलद्रन्ननिकरा भवन्ति त्वत्पूरा विदलितमहापातकिनराः महीद्राः सत्यन्ये फणिबहुलवल्मीकवलिताः फलं किं तैः स्फीतैरपि कपिशिवा मात्रशरणैः चिरं जीयात् सह्यः सलिलभृतसर्वावनितलः शरण्यारण्याप्ता मुनिवरा दीतिमुकरः वहन् गङ्गां मौलो दददथ सुधांशुं पुरहर तुषारोद्रोर्बालामपि वपुषि नेत्राग्रिजनितं सहर्तुं सन्तापं निजमपि न वैनूनममृतेः भजन् पत्नीर्मूर्तिस्तव जननि तीरे निवसति गतास्तुङ्गं शृङ्गं तव जननि तातस्य विबुधाः पिबन्तस्तत्पुण्यं जनिमृतिहरं नव्यममृतं परं सेवा याता मरवरवधूकेलिमुदिता भजन्ते सत्यं ते सपदि ननु सौम्यं दिविशदां वरं भृङ्गस्तुङ्गस्तव वितत तीरद्रुमगताः पिकाः काकादूकापि शकुनयोऽपि सुजनयः अनासाधाम्ब त्वाम् अमृत तुलितामल्प सुकृता वरं प्रासादाग्रे जननि निवसन्तोऽपि न नृपाः अनल्पावर्तं ते सलिलमपि वीक्षामलतरं नरा नावर्तन्ते जननि भुवि भूयो भववने निबध्रन्तः सेवाज्वलिमपि हिते साधुमहिते न तिष्ठन्ते दीनाधरणिपतये दूनवदना पिबन् पानीयं ते पुलिनतलशायी पतिगतः समाजिघ्नन्मातः स्फुटजलजजातं परिमलं कलं कुर्वन् कर्णे पिकवरवधूटी कलकलं रसालद्रो मूले रसयति रसं कञ्चन जनः वसन्तः सन्तो ये महति किल दूरेऽपि विषये स्मरन्तस्त्वां स्रात्वा द्रुतमुषसि कुत्रापि पयसि पठन् ये ते भक्त्या चरितमविगीतं तव परं तुनीनां धन्यानां भवति दुरीनां भवति स्वया संसक्तानामपि तटगताः स्वल्पसरितां मुदा संस्तुर्यर्हा महितचरितानामपि सतां निरीक्षन्ते नै
नैके नृपवदपि लोके यदि धनैः कथङ्कारं गच्छे तव महिमपारं मम मतिः तनोश्चेदुर्भूतैस्तनुभिरपि जात्येव जननी पयोभिः पुष्यन्ति स्वसुतमपि शंसन्ति निगमाः पयो भूयाजस्रं प्रचुरचरदेशावनपरा न जाने केषां वा जननि वचसा त्वं नुतिपदं नगो नागो वाहं तटुभुवि भवेयं तव परं मृगो वाप्यन्यस्मिन् जनुषि जडधीरं भवेगः भवेयं भिक्षुर्वा परमकृपणो भूमिवलये न दूरे ते देशे धनुदतुलितो भूपतिरपि समभ्येति त्वां स सुरसरिदपि स्वाददुतये स्वयम्भूसन्दिष्टा प्रतिसममिति स्कन्दिविनुतिम् अजानिर्भिर्मध्ये मुनिकुलभवैस्यां कतिपयैः परं पञ्चस्वेकां जननि भुवि गङ्गासु गणितां बहुस्त्रोताख्याते चुलकित महाद्भेरपि मुनेः परं मान्येऽम्ब श्रीधर शुचिशिरस्तः समुदिते श्रुतातिस्रोताया भयमधिगता जह्नुमुनितोरप्यं गङ्गा किं श्रीधरपदभवां त्वां तुलयितुं विशालस्त्वत्तोऽपि प्रचुरतर नाव्याम्बुविदिता विशन्त्यब्धिं नगः परमरुतर ग्राहमकराः गिरीन्द्रादा वादेरु भयतटके दारमिलना दमोगा शेषाम्बुस्त्वमिव ननु नालोकितटिनी गिरीशोत्तं सार्हा परमहिमशैलाद् भुवमिता तटी दिव्यात् द्रम्बादिश दनिमिषाद्यदि सलिला समा मन्दाकिन्या सुरभिकुमुदाक्षा विजयसे परं न त्वं मातस्तपन तनया संगकुलुषा परं कुम्भादन्ते विलसति तटे कोणनगरं स कुम्भेशो यस्मिन् जयति स शिवा मङ्गलपदा सुखं शेते शार्कीं जहदपि परं क्षीरजलिदिं विहातुं स्वीयं द्रागिव दशजनिक्लेशमवशः गताः पारं श्रुत्या पदजलदि पारेण दिशना विनीता न्याये वा मतिमतित मीमांसकमताः परं शिष्टा वैद्यागमगतिविदो ब्राह्मुखकृतो यतीशा याज्वानो जगति विदिता यत्पुरगताः कृतं वारणस्यामपि चिरमदं ममितं निवासं यत्राहुः समुचितमुपायं स्मृतिविदः परं कन्यातीतं विलसति च धन्यां भुविदितं त्वयासीत् पूतं तत्पुरमुभय पार्श्व प्रसृतया जनिं भूयो यायां यदि भुवि भवेयं तव जले कुलीरः कर्मो वा तिमिरपि वकोटश्च करटः तृणं मन्वे देवी त्रिदिवमपि पद्मासनभुवं मता मुक्तिं शुक्तिं तनुमिव न मे शक्तिरयते प्रकृते वाल्पीयो यदपि विरसं भाति कलुषं वचो मेना स्वाद्यं ननु भुवि कवीनां रसविदाम् इदं ते संस्तुत्या तदपि विमलीभूय महतां सतां वन्यस्त्रोतः पयैव भजेतैव हृदयं पयोभिः पुष्टानां कनकतटिनी त्वं तटभुवां बहूनां बालानामिह समधिकैरम्बकनकैः सदा पूर्णन् कोशानपि विदधति वत्सलतरा महीकर्तुं रत्नैर्भजसि किमु रत्नाकरमपि पदा प्राप्तं पङ्कं प्रतनमपि पङ्कं हरति ते ब्रह्मोऽयं चेद्भूयान् भ्रममपि हरत्यम्बसपरम् अयं जाड्यं नृणां जरयति जलस्यापि जडिमा स्वयं चैते भङ्गाबत कलुषभङ्गं विदधति गिरीशस्या भूस्त्वं जननि शिरसाः सा हरिपदात् युवा नाम्ना गङ्गे ननु विबुध लोकैकविदिते न मुच्युत्सु सङ्गं तव यदि परं श्रीपतिरसौ ततस्ते दक्षिण्यं प्रतितमिह हेतुत्वमयते तवोत्सङ्गे रङ्गे विलसति किल श्रीपतिरसौ वहन्निद्रामुद्रां शिशुरिव जनन्याः प्रथमजः भजान् वातं शीतं तटयुगतरूणामविरतं कलं गीतं शृण्वन्नपि पिकवधूनां श्रुतिहितं प्रशस्यान् स्वावासानविरत नदी मातृकथया समीकृत्याहुरैरपि सपति देशान्तरभुवः भजन्ते चोलस्ते किल धरणिपालाधरदूताः त्वदीयैः स्तोत्रोभिः श्रियमनुपमा भारततले मता मायामेया विबुधनिवहैस्त्वं मुररिपोः पुरासा
राजर्षेरपि भुवि कवेरस्य दुहिता अदीनां कुर्वाणां भूमत नदीनामपि वरा पयोधीं सम्प्राप्ता परमति पवित्रा विजयसे परं लोपा मुद्रा ननु परमभद्रा कृतिरभूत् समासाद्या सीद्यां कलशजनिरल्पोऽपि स मुनिः चितौ दक्षो भक्षी कृतमनुजरचोनिगरणे समुद्रा चामेवा शिखरिवरमुद्रा वितरणे प्रकृत्यब्धिः स्तोत्रे स्वरविकृतितो द्रागपि शटैः विनिघ्नद्भिः स्वार्थानपि भुवि मखात् किं मम बुधैः अभक्तानां नृणामपि तटभुवां दूषणकृतां गतिर्मे कावेरी त्वमिह ददति वित्तमतुलं न मन्ये मान्यानां गुणलवैविहीनं मम वचः चमत्कारं चित्ते रचयितुमलं स्यादिदमिति मतं मे पूताया निरुपदि दया निघ्नमनसो जनन्या बालस्याबिलमिव परं ते मुदमिति लसत्स्वर्णाभिख्यां रमणमत रत्नाकरमिता वहन्तीमुत्सङ्गे शयितमपि पुंसां प्रथमजं सुदूरे द्रष्टुं त्यामचल कुलवृद्धस्तनुभुवां शिरः श्रीमानुच्चैर्वहति मृतपाष्पः किमु मुदा ऋणामन्या त्राहुर्भुवि निवसतां यत्तटयुगाद् विशुद्धिः कृच्छायः स्मृतिसमुदितां ये बहुविधः प्रतां याः पञ्चाप्ता जगति महतीनां च सरितां श्रुता तास्वेका त्वं ननु जननी गङ्गासु जयति इति नारायणकविविरचिता कावेरी लहरी समाप्ता।